अङ्गवङ्गसिन्धुराष्ट्रकूटकोटिसंयुतां देवसिन्धुनर्मदादिसिन्धुसङ्घशोभितां शैलराजविन्ध्यसह्यशैलपङ्क्तिरक्षितां पुण्यभूमिमादरन्नमामि भारताम्बिकाम्। नमस्कारः मित्राणि, सर्वेभ्यः स्वातन्त्र्यदिनस्य शुभाशयाः। अस्माकं राष्ट्रं भारतं 1747 तमे वर्षे आगस्ट् मासे 15 दिनाङ्के स्वतन्त्रम् अभवत्। ततः पूर्वम् आङ्ग्लाः 200 वर्षाणि अस्माकं देशस्य प्रशासनं कृतवन्तः। ते असहनीयं कष्टं भारतीयेभ्यः दत्तवन्तः इति भारतीयाः तेषां विरुद्धम् आन्दोलनं कृत्वा स्वतन्त्रं प्राप्तवन्तः। अद्य 78 वर्षस्य स्वातन्त्र्यदिनमस्ति। स्वातन्त्र्यदिनस्य स्मरणार्थं वयं प्रतिवर्षम् उत्सवम् आचरामः। देशे सर्वत्र राजकीयनेतारः, शालासु छात्राः, अध्यापकाश्च वैभवेन उत्सवमिदम् आचरन्ति। स्वातन्त्र्ययुद्धे ये च नेतारः, देशभक्ताः क्लेशं प्राप्तवन्तः, प्राणार्पणं कृतवन्तः, तेषां स्मरणं स्मृतिं च कुर्वन्ति। इदानीम् अस्माभिः अस्माकं राष्ट्रस्य प्रगतिः करणीया, कीर्तिः प्रसारणीया, तदा अस्माकं जीवनं धन्यं भविष्यति। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।